अथैकादशोऽध्यायः अथ एकादशोऽध्यायः शौनक उवाच अथे ममर्थम् पृच्छामो भवन्तम् बहुवित्तमम् समस्ततन्त्रराद्धान्ते भवान् भागवत तत्त्ववित् तान्त्रिकाः परिचर्यायाम् केवलस्य श्रियः अंगोपांगाधाकम कल्पयन्ति यथा चयैः तन्नो वर्णय भद्रं ते क्रियायोगं बुभुत्सतां येन क्रिया ये नैपुणेन मर्त्यो यायादमर्त्यतां सूतो वाचो नमस्कृत्य गुरून् वक्ष्ये विभूतीर्वैष्णवीरपि याः प्रोक्ता वेदतन्त्राभ्या माचार्यैः पद्मजादिभिः मायाद्यैर्नबभिस्तत्त्वै सा विकारमयो विराट् निर्मितो दृश्यते यत्र सचित्के भुवनत्रयम् <Sess> <Sess> एतद्वै पौरुषम् रूपम् भूः पादौ द्यौः शिरो नभ नाभिः सूर्योऽक्षिणी नासे वायुः कर्णौ दिशः प्रभोः प्रजापतिः प्रजननामपानो मृत्युरीषितुः तद्बाहवो लोकपाला मनश्चन्द्रो भ्रुवौ यमः लज्जोत्तरो धरो लोभो दंता ज्योत्स्ना स्मयो भ्रमः रोमाणि भूरुहा भूम्नो मेघाः पुरुषमूर्धजाः यावानयं पुरुषो यावत्या संस्थयामितः तावानसाबपि महापुरुषो लोकसंस्थया कौस्तुभव्यपदेशेन स्वात्मज्योतिर्विभर्त्यजः तत्प्रभाव्यापिनी साक्षात् श्रीवत्समुरसा विभुः स्वमायाम्बनमालाख्याम् नानागुणमयीम् दधत् वासः छन्दोमयम् पीतम् ब्रह्मसूत्रम् त्रिभृत्स्वरम् विभर्ति सांख्यम योगम च देवो मकर कुंडले मौलिम पदम पारमेष्ठ्यम सर्वलोका भयंकर अव्याकृत मनंताख्य मासनम ओजहासहो सहो बलयुतम् मुख्यतत्त्वम् गदाम् दधत् अपाम् तत्त्वम् दरवरम् तेजस्तत्त्वम् सुदर्शनम् नभोनिभम् नभस्तत्त्वा मसिम् चर्म तमोमयम् कालरूपम् धनुः शार्ङ्गम् तथा कर्ममये शुधिम् इंद्रिया शराहु राकूतीर स्यनम तन्मा मुद्रयाथक्रियाता मंडल देवजनम दीक्षा संस्कारत्म पीचरिया भगवत आत्मनो दुरीत भगवान् भगशब्दार्थम् लीलाकमलमुद्वहन् धर्मम् यशश्च भगवांश्चामरव्यजने भजतु आतपत्रम् च वैकुण्ठम् द्विजाधामाकुतोभयम् त्रिविद्वेदः सुपर्णाख्यो यज्ञम् महति पूरुषम् अनपायनी भगवती श्रीः साक्षादात्मनोहरेः विश्वक्सेनस्तत्रमूर्तिर्विदितः पार्षदाधिपः नन्दादयोऽष्टौ द्वाहस्थाश्च तेणिमाद्या हरेर्गुणाः वासुदेवः सङ्कर्षणः प्रद्युम्ना पुरुषा स्वयं अनिरुद्धाइति ब्रह्मन् मूर्तिब्युहो भिधियते सबिश्वस्तयजसा प्राग्या स्तुरिया इति वृत्ति भी अर्थेन्द्रियाशयक्यानाइर भगवान् परिभाव्यते अंगोपांगायुदाकल्पयिर भगवांस्तच्चतुष्टयम् बिभर्ति स्म चतुर्मूर्त्तिर्भगवान् हरिरीश्वरः द्विजऋषभस एष ब्रह्मयोनिः स्वयम् दृक् स्वमहिमपरिपूर्णो मायया च स्वयैतत् सृजति हरति त्याख्ययाना वृताक्षो विवृत इव निरुक्तस्तत्परैरात्मलभ्य श्रीकृष्ण कृष्ण सख राजन्यवंशदहना नपवर्गवीर्या गोविन्द गोपवनिता ब्रजभृत्यगीता। तीर्थश्रवः श्रवणमङ्गलपारहिभृत्यान् य इदम् कल्य उत्थाय महारपुरुषलक्षणम् तच्चित्तः प्रयतो जप्त्वा ब्रह्म शौनकौ शौनगौवाच शुको यदाह भगवान् विष्णुराताय शृण्वते गणो मासि मासि सप्तकः तेषाम् नामानि कर्माणि संयुक्तानामधीश्वरैः ब्रूहिणः श्रद्दधानानाम् व्यूहम् सूर्यात्मनो हरेः सूतौ उवाच अनाद्यविद्यया विष्णो त्मनः सर्वदेहिनाम् निर्मितो लोकतन्त्रोऽयम् लोकेषु परिवर्तते एक एव हि लोकानाम् सर्ववेदक्रियामूल सर्ववेदक्रियामूलमृषिभिर्बहुदोदितः कालो देशः क्रिया कर्ता करणम् कार्यमागमः द्रव्यम् फलमिति ब्रह्मन् नवोक्तो जया हरिः मध्वादिषु भगवान् भगवान्कालरूपधृक् लोकतन्त्राय चरति पृथग्द्वादशभिर्गणैः धाता कृतस्थलीहेतिर् बासुकी रथकृण्मुने पुलस्त्यस्तुम्बुरुरिति मधुमासम् नयन्त्यमी अर्यमापुलहोऽथौजाः प्रहेतिः पुञ्जिकस्थली नारदः कच्छनीरश्च नयन्त्येते स्म माधवम् मित्रोत्रिहि पावरुषेयोथा तक्षको में कहा रथस्वनायती है ते शुक्रमासम नयंत्यमि वशिष्ठो बर्णोरंभा सहजन्यस्तथा हुँ हु, हु। शुचिमाशम् नयन्त्यमी इन्द्रो विश्वावसुः श्रोता एलापत्रस्तथाङ्गिरा प्रम्लोचाराक्षसो वर्यो नभो मासम् नयन्त्यमी विवश्वानुग्रसेनश्च व्याघ्र आसारणो भृगुः अनुम्लोच शङ्खपालो नभस्याख्यम् नयन्त्यमी पूषा धनञ्जयो बातः सुषेणः सुरुचिस्तथा गृताची गौतमश्चेति तपोमासं नयन्त्यमी क्रतुर्वर्चा भरद्वाजः पर्जन्यहासेन सेनजित्तथा विश्व ऐरावतश्चैव तपस्याख्यम् नयन्त्यमी अथांशुः कश्यपस्तार्क्ष्य ऋतसेनस्तथोर्वशी विद्युच्छत्रुर्महाशङ्खः सहोमासम् नयन्त्यमी भगः स्फूर्जोरिष्टनेमि रूर्ण आयुश्च पञ्चमः कर्कोटकः पूर्वचित्तिः पुष्यमासम् नयन्त्यमी त्वष्टारिचीकतनयः कम्बलश्चातिलोत्तमा ब्रह्मापेतोऽथ शतजिद् धृतराष्ट्र विष्णुरश्वतरो विष्णुरश्वतरोरम्भा सूर्यवर्चाश्च सत्यजित् विश्वामित्रोमघापेत ऊर्जमासम् नयन्त्यमी एता भगवतो विष्णो रादित्यस्या विभूतयः स्मरताम् सन्ध्ययोर्नॄणाम् हरन्त्यम् हो दिने दिने द्वादशस्वपि मासेषु देवोऽसौ षड्भिरस्य वै चरन् समन्तात्तनुते परत्रेह च सन्मतिम् सामर्ग्यजुर्भिस्तल्लिङ्गैर् ऋषयः संस्तुवन्त्यमुम् गन्धर्वास्तम् प्रगायन्ति नृत्यन्त्यप्सरसोऽग्रतः उन्नह्यन्ति रथम् नागा ्रामण्यो रथयोजकाः चोदयन्ति रथम् पृष्ठे नैरृता बलशालिनः बालखिल्याः सहस्राणि षष्ठिर्ब्रह्म ऋषयोमलाः पुरतोऽभिमुखम् यान्ति स्तुवन्ति स्तुतिभिर्विभुम् एवम् ह्यनाधिनिधनो भगवान भगवान्रीश्वर कल्पे कल्पे स्वत्मा व्यूह व्यज ये श्रीमदभागवते महापुराणे पारमहंस्यां संहितायां स्कंधे आदि व्यूह विवरणशोध्याय